प्रचोदय शन्नो देवी रविष्टयापो भवन्त पीतये हरि ओम स्वस्ति अधर्वण सामवेद पारायणानन्तरं उत्तरोत्तरे अधर्वणवेदप्रिया अधर्वणवेदपारायणमदारय ओम भूर्भुवस्सुः भूर्भुवस्सुः भगवोत्थाय भगवोत्थानि ड्रुम्नाय ड्रुम्नं ये अस्ते निधायो वाजि सुवर्ण ज्योतिः हरि ओम अंदरू కూడా చెప్పండి धर्मस्य जयोस्तु धर्मस्य जयोस्तु धर्मस्य जयोस्तु धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु अधर्मस्य नाशोस्तु अधर्मस्य नाशोस्तु अधर्मस्य नाशोस्तु प्राणिषु प्राणिषु सद्भावनास्तु सद्भावनास्तु प्राणिषु सद्भावनास्तु सद्भावनास्तु विश्वस्य